श्रीमद् रामायणे सुन्दरकाण्डे सप्तपञ्चाशः सर्गः। सचन्द्रकुमुदं रम्यं सार्ककारण्डवं शुभं तिक्षश्रवणकादम्बम् अभ्रशैवालशाद्वलं पुनर्वसु महामीनं लोहिताङ्गमहाग्रहम् ऐरावतमहाद्वीपं स्वातिहंसविलोलितं वातसङ्गादजालोर्मि चन्द्रांशु शिशिराम्बुमत् भुजङ्गयक्षगन्धर्व प्रबुद्धकमलोत्पलं हनुमान् मारुतगतिः महानौरिव सागरम् अपारम् अपरिश्रान्तः कुप्लुवे गगनार्णवं ग्रसमान इवाकाशं तारादिपमिवोलिगन् हरन्निव सनक्षत्रं गगनं सार्कमण्डलं मारुतस्यात्मजः श्रीमान् कपिर्व्योमचरो महान् हनुमान् मेघजालानि विकर्षन्निव गच्छति पाण्डरारुणवर्णानि नीलमाञ्जिष्टकानि च हरितारुणवर्णानि महाभ्राणि चकाशिरे प्रविशन्नभ्रजालानि निष्क्रमं च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते विविधाभ्रगणापन्न गोचरो धवलाम्बरः दृश्यादृश्यतनुर्वीरः तदा चन्द्रायतेऽम्बरे ताक्षायमानो गगने बभासे वायुनन्दनः धारयन् मेघबृन्दानि निष्पदं च पुनः पुनः नदन्नादेन महसा मेघस्वनमहास्वनः प्रवरान् राक्षसान् हत्वा नाम विश्राव्य चात्मनः आकुलां नगरीं कृत्वा व्यथयित्वा च रावणम् अर्दयित्वा बलं घोरं वैदेहीम् अभिवाद्य च आजगाम महातेजाः पुनर्मध्येन सागरं पर्वतेन्द्रं सुनाभं च समुपस्पृश्य वीर्यवान् जामुक्ता इव नाराचो महावेग्योऽप्युपागतः स किञ्चित् अनुसम्प्राप्तः समालोक्य महागिरिं महेन्द्रं मेघसङ्काशं ननादहरिपुङ्गवः सपूरयामास कपिः दिशो दश समन्ततः नदन्नादेन महता मेघस्वन महास्वनः सतं देशम् अनुप्राप्तः सुहृद्दर्शनलालसः ननाद हरिशार्दूलो लाङ्गूलं चाप्यकम्पयत् तस्य नानद्यमानस्य सुपर्णाचरिते पथि फलतीवस्य घोषेण गगनं सार्कमण्डलं ये तु तत्रोत्तरे तीरे समुद्रस्य महाबलाः पूर्वं सम्मिष्टिताः शूराः वायुपुत्र दिदृक्षवः महतो वायुनन्नस्य तोयदस्येव गर्जितं शुश्रूस्ते तदा घोषम् ऊर्वेगं हनूमतः ते दीनवदनाः सर्वे शुश्रुवुः काननौकसः वानरेन्द्रस्य निर्घोषं पर्जन्यनिनदोपमं निशम्य नदतो नादं वानरास्ते समन्ततः बभूवुरुत्सुकाः सर्वे सुहृद्दर्शनकाङ्क्षिणः जाम्बवांस्तु हरिश्रेष्ठः
प्रीतिसंहृष्टमानसः उपामन्त्र्य हरीन् सर्वान् इदं वचनमब्रवीत्। सर्वथा कृतकार्योऽसौ हनूमान् नात्र संशयः। न ह्यस्याकृतकार्यस्य नाद एवं विधो भवेत्। तस्य बाहुर्वेगं च निनादं च महात्मनः। निशम्य हरयो हृष्टाः समुत्पेतुस्ततस्ततः। ते नगाग्राणि शिखरानि च प्रहृष्टा समपद्यन्त हनूमन्तं दिदृक्षवः। ते प्रीता पादपाग्रेषु गृह्य शाखासु पुष्पिताः। वासांसीव प्रशाखाश्च समाविद्यन्तवानराः। गिरिगह्वरसंलीनो यथा गर्जति मारुतः। एवं जगर्ज बलवान् हनूमान् मारुतात्मजः। तमब्रगणसङ्काशम् आपदन्तं महाकपिं दृष्ट्वा ते वानराः सर्वे तस्तु प्राञ्जलयस्तदा। ततस्तु वेगवांस्तस्य गिरिनिबक्कपिः निपपात महेन्द्रस्य शिखरे पादपाकुले। हर्षेणापूर्यमानोऽसौ रम्ये पर्वतनिर्जरे। छिन्नपक्षैवाकाशात् पपात धरणीधरः। ततस्ते प्रीतमनसः सर्वे वानरपुङ्गवाः हनूमन्तं महात्मानं परिवार्योपतस्थिरे। परिवार्य च ते सर्वे परां प्रीतिम् उपागताः। प्रहृष्टवदनाः सर्वे तमरोगमुपागतम् उपायनानि चादाय मूलानि च फलानि च प्रत्यर्चयन् हरिश्रेष्ठं हरयो मारुतात्मजं। हनुमांस्तु गुरून् वृद्धान् जाम्बवत् प्रमुखांस्तथा। कुमारम् अङ्गदं चैव सोऽवन्दत महाकपिः। हनूमांस्तु गुरून् वृद्धान् जाम्बवत् प्रमुखांस्तदा। कुमारम् अङ्गदं चैव सोऽवन्दत महाकपिः। सताभ्यां पूजितः पूज्यः कपिभिश्च प्रसादितः। दृष्टासीथेति विक्रान्तः संक्षेपेण न्यवेदयत्। निषसाद च हस्तेन गृहीत्वा वालिनः सुतं। रमणीये वनोद्देशे महेन्द्रस्य गिरेस्तदा। हनुमानब्रवीदृष्टः तदा तान् वानरर्षभान्। अशोकवनिका संस्था दृष्टा सा जनकात्मजा। रक्ष्यमाणासु घोराभिः राक्षसीभिरनिन्दिता। एकवेणीधरा बाला रामदर्शनलालसा। उपवासपरिश्रान्ता जटिला मलिनाकृशा। ततो दृष्टेति वचनं महार्तम् अमृतोपमं। निशम्य मारुतेः सर्वे मुदिता वानरा भवन्। श्वेलन्त्यन्ये नदन्त्यन्ये गर्जन्त्यन्ये महाबलाः। चक्रुक्किलिकिलामन्ये प्रतिगर्जन्ति चापरे। केचिदुच्छ्रितलाङ्गूलाः प्रहृष्टा कपिकुञ्जराः। अञ्चितायत दीर्घानि लाङ्गूलानि प्रविव्यधुः। अपरे च हनूमन्तं वानरा वारणोपमम्। आप्लुप्य गिरिशृङ्गेभ्यः संस्पृशन्ति स्म हर्षिताः। उक्तवाक्यं हनूमन्तं
अङ्गदस्तम् अथाब्रवीत् सर्वेषां हरिवीराणां मध्ये वाचमनुत्तमां सत्त्वे वीर्येण ते कश्चित् समो वानर विद्यते यदवप्लुत्य विस्तीर्णं सागरं पुनरागतः जीवितस्य प्रदाता नः त्वमेको वानरोत्तम त्वत्प्रसादात् समेष्यामः सिद्धार्था राघवेन तु अहो स्वामिनि ते भक्तिः अहो वीर्यम् अहो धृतिः दिष्ट्या दृष्टा त्वया देवी रामपत्नी यशस्विनी दिष्ट्या त्यक्षति काकुत्स्थः शोकं सीतावियोगजं तदोङ्गदं हनुमन्तं जाम्बवन्तं च वानराः परिवार्य प्रमुदिता बेजिरे विपुलाशिराः श्रोतुकामा समुद्रस्य लङ्घनं वानरोत्तमाः दर्शनं चापि लङ्कायाः सीताया रावणस्य च तस्तु प्राग्जलयत् सर्वे हनुमत्मदनोन्मुखाः तस्थौ तत्राङ्गदः श्रीमान् वानरैर्बहुभिर्वृतः उपास्यमानो विबुधैः दिवि देवपतिर्यथा हनुमता कीर्तिमता यशस्विना तथाङ्गदेनाङ्गदबद्धबाहुना मुदा तदाद्यासितमुन्नतं महन् महीधराग्रं ज्वलितं श्रियाभवत् इत्याशे श्रीमद् रामायणे सुन्दरकाण्डे सप्तपञ्चाशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।